अथ 34 सर्गः। ततः कमलपत्राक्षश्यामो निरुपमो महान् उवाच रामस्तम् सूतम् पितुराख्याहि मामिति। स रामप्रेषितः क्षिप्रम् सन्तापकलुषेन्द्रियम् प्रविश्य नृपतिम् सूतो निःश्वसन्तम् ददर्शः। उपरक्तमिवादित्यम् भस्मच्छन्नमिवानलम् तटाकमिव निस्तोयमपश्यज्जगतीपतिम्। आबोध्य च महाप्राज्ञः परमाकुलचेतनम् राममेवानुशोचन्तम् सूतः प्राञ्जलिरब्रवीत्। तम् वर्धयित्वा राजानम् पूर्वम् सूतो जयाशिषा भयविक्लवया वाचा मन्दया श्लक्ष्णया ब्रवीत्। अयम् स पुरुषव्याघ्रो द्वारि तिष्ठति ते सुतः ब्राह्मणेभ्यो धनम् दत्त्वा सर्वम् चैवोपजीविना। स त्वाम् पश्यतु भद्रम् ते रामः सत्यपराक्रमः। सर्वान् सुहृद आपृच्छ्य त्वाम् हीदानीम् दिदृक्षते। गमिष्यति महारण्यम् तम् पश्य जगतीपते। वृतम् राजगुणैः सर्वैरादित्यमिव रश्मिभिः स सत्यवाक्यो धर्मात्मा गाम्भीर्यात् सागरोपमः। आकाश इव निष्पङ्को नरेन्द्रः प्रत्युवाच तम् सुमन्त्राणय मे दारान् ये केचिदिह मामकाः। दारैः परिवृतः सर्वैर्द्रष्टुमिच्छामि राघवम्। सोऽन्तः पुरमतीत्यैव स्त्रियस्तावाक्यमब्रवीत्। आर्यो ह्वयति वो राजा गम्यताम् तत्र माचिरम्। एवमुक्ता स्त्रियः सर्वाः सुमन्त्रेण नृपाज्ञया प्रचक्रमुस्तद्भवनम् भर्तुराज्ञाय शासनम्। अर्धसप्तशतास्तत्र प्रमदास्ताम्रलोचनाः कौसल्याम् परिवार्याथ शनैर्जग्मुर्धृतव्रताः। आगतेषु च दारेषु समवेक्ष्य महीपतिः उवाच राजा तम् सूतम् सुमन्त्राणय मे सुतम्। ससूतो राममादाय लक्ष्मणम् मैथिलीम् तथा जगामाभिमुखस्तूर्णम् सकाशम् जगतीपतेः। स राजा पुत्रमायान्तम् दृष्ट्वा चारात् कृताञ्जलिम् उत्पपातासनात्तूर्णमार्तस्त्रीजनसंवृतः। सोऽभिदुद्राववेगेन रामम् दृष्ट्वा विशाम्पतिः तमसम्प्राप्य दुःखार्तः पपात भुवि मूर्च्छितः। तम् रामोऽभ्यपतत्क्षिप्रम् लक्ष्मणश्च महारथः। विसञ्ज्ञमिव दुःखेन सशोकम् नृपतिम् तथा। स्त्रीसहस्रनिनादश्च सञ्जज्ञे राजवेश्मनि। हा हा रामेति सहसा भूषणध्वनिमिश्रितः। तम् परिष्वज्य बाहुभ्याम् तावुभौ रामलक्ष्मणौ पर्यङ्के सीतया सार्धम् रुदन्तः समवेशयन्। अथ रामो मुहूर्तस्य लब्धसंज्ञम् महीपतिम् उवाच प्राञ्जलिर्बाष्पशोकार्णवपरिप्लुतम्। आपृच्छे त्वाम् महाराज सर्वेषामीश्वरोऽसि नः। प्रस्थितम् दण्डकारण्यम् पश्य त्वम् कुशलेन माम्। लक्ष्मणम् चानुजानीहि सीता चान्वेतु माम् वनम्। कारणैर्बहुभिस्तथ्यैर्वार्यमाणौ न चेच्छतः। अनुजानीहि सर्वान्नः शोकमुत्सृज्यमानदा। लक्ष्मणम् माम् च सीताम् च प्रजापतिरिवात्मजान् प्रतीक्षमाणमव्यग्रमनुज्ञाम् जगतीपतेः। उवाच राजा सम्प्रेक्ष्य वनवासाय राघवम्। अहम् राघव कैकेय्या वरदानेन मोहितः। अयोध्यायाम् त्वमेवाद्य भव राजा निगृह्य माम्। एवमुक्तो नृपतिना रामो धर्मभृताम् वरः। प्रत्युवाचाञ्जलिम् कृत्वा पितरम् वाक्यकोविदः। भवान् वर्षसहस्राय पृथिव्या नृपते पतिः। अहम् त्वरण्ये वत्स्यामि न मे राज्यस्य काङ्क्षिता। 95 च वर्षाणि वनवासे विहृत्यते। पुनः पादौ ग्रहीष्यामि प्रतिज्ञाम् तेन राधिपा। रुदन्नार्तः प्रियम् पुत्रम् सत्यपाशेन संयुतः। कैकेय्या चोद्यमानस्तु मिथो राजा तमब्रवीत्। श्रेयसे वृद्धये तात पुनरागमनाय च। गच्छस्वारिष्टमव्यग्रः पन्थानमकुतो भयम्। न हि सत्यात्मनस्तात धर्माभिमनसस्तव। सन्निवर्तयितुम् बुद्धिः शक्यते रघुनन्दन।
अद्यत्विदानीम् रजनीम् पुत्रमागच्छ सर्वथा एकाहम् दर्शनेनापि साधु तावच्चराम्यहम् मातरम् माम् च सम्पश्यन् वसे मामद्य शर्वरीम् तर्पितः सर्वकामैस्त्वम् श्वः काल्ये साधयिष्यसि दुष्करम् क्रियते पुत्र सर्वथा राघवप्रिया त्वया हि मत्प्रियार्थम् तु वनमेवमुपाश्रितम् न चैतन्मे प्रियम् पुत्रशपे सत्येन राघव छन्नया चलितस्त्वस्मि स्त्रिया भस्माग्निकल्पया वञ्चनाया तु लब्धामेताम् त्वम् निस्तर्तुमिच्छसि अनया वृत्तसादिन्या कैकेय्याभिप्रचोदितः न चैतदाश्चर्यतमम् यत्त्वम् ज्येष्ठः सुतो मम अपानृतकथम् पुत्रपितरम् कर्तुमिच्छसि अथ रामस्तदा श्रुत्वा पितुरार्तस्य भाषितम् लक्ष्मणेन सह भ्रात्रा दीनो वचनमब्रवीत् प्राप्स्यामि यानद्य गुणान् को मे श्वस्तान् प्रदास्यति अपक्रमणमेवातः सर्वकामैरहम् वृणे इयम् सराष्ट्रा सजना धनधान्यसमाकुला मया विसृष्टा वसुधा भरताय प्रदीयता वनवासकृता बुद्धिर्न च मेऽद्य चलिष्यति यस्तु युद्धे वरो दत्तः कैकेय्यै वरदत्वया दीयतान्निखिलेनैव सत्यस्त्वम् भव पार्थिव अहम् निदेशम् भवतो यथोक्तमनुपालयन् 14 समावत्स्ये वने वनचरैः सह मा विमर्शो वसुमती भरताय प्रदीयता न हि मे काङ्क्षितम् राज्यम् सुखमात्मनि वा प्रियम् यथा निदेशम् कर्तुम् वै तवैव रघुनन्दना अपगच्छतु ते दुःखम् मा भूर्बाष्परिप्लुतः न हि क्षुभ्यति दुर्धर्षः समुद्रः सरिताम् पतिः नैवाहम् राज्यमिच्छामि न सुखम् न च मेदिनीम् नैव सर्वाणि मान् कामान्न स्वर्गम् न च जीवितुम् त्वामहम् सत्यमिच्छामि नानृतम् पुरुषर्षभा प्रत्यक्षम् तव सत्येन सुकृतेन च ते शपे न च शक्यम् मया तात स्थातुम् क्षणमपि प्रभो सशोकम् धारयस्वेमम् न हि मेऽस्ति विपर्ययः अर्थितो ह्यस्मि कैकेय्या वनम् गच्छेति राघव मया चोक्तम् व्रजामीति तत्सत्यमनुपालये मा चोत्कण्ठान् कृथा देव वने रंस्यामहे वयम् प्रशान्तहरिणाकीर्णे नानाशकुनिनादिते पिता हि दैवतम् तात देवतानामपि स्मृतम् तस्माद्दैवतमित्येव करिष्यामि पितुर्वचः 14 वर्षेषु गतेषु नृपसत्तमा पुनर्द्रक्ष्यसि माम् प्राप्तम् सन्तापोऽयम् विमुच्यताम् येन संस्तम्भनीयोऽयम् सर्वो बाष्पकलो जनः सत्त्वम् पुरुषशार्दूल किमर्थम् विक्रियाङ्गतः पुरम् च राष्ट्रम् च मही च केवला मया विसृष्टा भरताय दीयता अहम् निदेशम् भवतो न पालयन् वनम् गमिष्यामि चिराय सेवितुम् मया विसृष्टाम् भरतो महीमिमाम् सशैलखण्डाम् सपुरोपकाननाम् शिवासु सीमास्वनुषास्तु केवलम् त्वया यदुक्तम् नृपते तथास्तु तत् न मे तथा पार्थिवधीयते मनो महत्सु कामेषु न चात्मनः प्रिये यथा निदेशे तव शिष्टसम्मते व्यपैतु दुःखम् तव मत्कृते नघ तदद्य नैवानघ राज्यमव्ययम् न सर्वकामान् वसुधाम् न मैथिलीम् न चिन्तितम् त्वामनृतेन योजयन् वृणीय सत्यम् व्रतमस्तु ते तथा फलानि मूलानि च भक्षयन् वने गिरींश्च पश्यन् सरितः सरांसि च वनम् प्रविश्यैव विचित्रपादपम् सुखी भविष्यामि तवास्तु निर्वृतिः एवम् स राजा व्यसनाभिपन्नस्तापेन दुःखेन च पीड्यमानः आलिङ्ग्यपुत्रम् सुविनष्टसंज्ञो भूमिम् गतो नैव चिचेष्ट किञ्चित् देव्यः समस्तारुरुदः समेतास्ताम् वर्जयित्वा नरदेवपत्नी रुदन् सुमन्त्रोऽपि जगाममूर्च्छाम् हाहाकृतम् तत्र बभूव सर्वम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 34 सर्गः।